मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अनन्तरं विद्यते वार्तिकः ऋते च तृतीया समासे इति। ऋते च ततः एव आरम्भः कर्तव्यः खलु। ऋते च तृतीया समासे ऋते च तृतीया समासे इत्यस्य तृतीया समासे अकारात् ऋतशब्दे परे पूर्वपरयोः अज्वर्णयोः वृद्धिः एकादेशः स्यात् इत्यभिप्रायः। अत्र सुखेन ऋतः इति विग्रहवाक्यप्रदर्शनं क्रियते। तत्र सुखेन ऋतः सुखार्तः इति। सुखेन ऋतः इत्यवस्थायां सुखेन इत्यत्र इन इति या तृतीया विभक्तिः वर्तते तस्य समासे तावत् लोपः भवति। तथा च लोपे सति सुख ऋत इत्यवस्थायां यद्यपि आद्गुणः इति सूत्रेण गुणः प्राप्तः, गुणे प्राप्ते गुणसूत्रस्य अपवादः अयं वार्तिकः भवति। तथा च अनेन वृद्धिः आगत्य तत्र वृद्धिः नाम आकारः आगच्छति। ऋकारस्थाने यदि आगच्छति सः आकारः रपरः आगच्छति। उरण्रपरः इति पूर्वमुक्तं वर्तते। तथा च उरण्रपरः इति सूत्रेण रपरत्वेन आगच्छति इति कृत्वा तत्र आर् इत्यादेशः भवति। तथा च सुकार्तः इति रूपं सिद्ध्यति इत्यभिप्रायः। सुकार्तः इति सुख ऋतः सुकार्तः इति। एवम् अवगतं वा? एवञ्च सुकार्तः इति रूपं सिद्ध्यति इत्यर्थः। तत्र प्रश्नं करोति तृतीया किम् इति। तृतीया इति किम् इति प्रश्नं करोति तत्र। अर्थात् तत्र अयम् अभिप्रायः अर्थात् समासग्रहणस्य उदाहृतविग्रहवाक्यम् एव प्रत्युदाहरणं भवति। तृतीया इत्यंशस्य प्रयोजनं किम् इति पृच्छति सः। तृतीया अर्थात् तृतीया समासे एव भवति इति किमर्थं वदन्ति इत्युक्ते तत्र परमश्चासौ ऋतश्च इति कर्मधारयसमासे तत्र वृद्धिः न भवति इत्यभिप्रायः। तत्र तु आद्गुणः इति गुणः एव भवति। तत्र परम ऋतः इत्यवस्थायां परमश्चासौ ऋतश्च इति कर्मधारयसमासः कृतः। तथा च तत्र किं भवति इत्युक्ते परम ऋतः इत्यवस्थायां ऋतशब्दे परे अपि तत्र न अनेन वार्तिकेन वृद्धिः आगच्छति, अपि तु आद्गुणः इति गुणः एव आगत्य परमर्थः इति भवति। अर् इत्यादेशः भवति, न तु आर् इत्यादेशः इत्यभिप्रायः। अवगतं वा? अनन्तरम् अन्यः वार्तिकः विद्यते प्रवत्सतरकम्बलवसनदशार्णानां ऋणे इति। प्रवत्सत अर्थात् वत्सतर कम्बल वसन दश ऋण एतेषां शब्दानां एतेषां ऋणशब्दे परे पूर्वपरयोः अज्वर्णयोः वृद्धिः एकादेशः स्यात् इत्यभिप्रायः। अर्थात् प्र इति शब्दस्य ऋणशब्दे परे, वत्सतर शब्दस्य ऋणशब्दे परे, कम्बल शब्दस्य ऋणशब्दे परे, वसन शब्दस्य ऋणशब्दे परे, दश शब्दस्य ऋणशब्दे परे, ऋणशब्दस्य ऋणशब्दे परे च किं भवति? पूर्वपरयोः वर्णयोः एकः वृद्धिः आदेशः भवति इत्यभिप्रायः। तत्र प्रथमम् उदाहरणं भवति प्रारणम् इति। प्रऋणम् इति स्थिते यद्यपि गुणः तत्र आगच्छति
तं बाधित्वा अनेन वार्तिकेन वृद्धिः भवति तथा च वृद्धिः आकारः ऋकारस्थाने तावत् रपरत्वेन भवति इति कृत्वा तथा च प्रार्णम् इति रूपं सिद्ध्यति। एवं वत्सतरार्णम् इति ऋणं नाम ऋणं जानन्ति खलु, पितृऋणं देवऋणम् इत्यादि ऋणम् इत्युक्ते यस्य कस्यापि यं कमपि पृष्ट्वा किञ्चित् धनं ददातु अनन्तरं ददामि इति स्वीकुर्वन्ति खलु मने ಒಳಗ तत्र यदि धनं स्वीकृत्य अनन्तरं ददामि इति वदन्ति खलु तदा सः ददाति, धनं ददाति, तस्य किं वदन्ति, ऋणम् इति वदन्ति। हिंदी भाषायां किं वदन्ति, कर्ज इति वा, तदेव कर्ज। ऋणम् इत्युक्ते कर्ज इत्यभिप्रायः। तथा च वत्सतरार्णं, वत्सतरः नाम शिशुवत्सः इत्यभिप्रायः। शिशुवत्सः अर्थात् गौः वर्तते खलु, गौः तत्र कनिष्ठगौः वर्तते चेत् तस्य वत्सतरः इति वदन्ति। वत्सतरः शिशुवत्सः इत्यभिप्रायः। तस्य क्रयणार्थं यदि कर्ज करोति, तस्य क्रयणार्थं कर्ज करोति चेत्, ऋणं करोति चेत् तर्हि वत्सतरार्णम् इति रूपं भवति। वत्सतर ऋणम् इति वत्सतरार्णम् इति रूपं भवति। तत्र वृद्धिः आगच्छति गुणं बाधित्वा। एवं अनन्तरं किं वर्तते, वत्सतरार्णं कम्बलार्णम् इति। कम्बल इति, कम्बल नाम इदानीं बहुत ठंड लगा तो कंबली इति वदन्ति खलु, कंबल, तस्य कम्बल, तस्य क्रयणार्थं धनम् अन्यं पृच्छामि चेत् तदा कम्बलार्णम् इति रूपं सिद्ध्यति। कम्बल ऋणम् इत्यवस्थायां गुणं बाधित्वा आर् इत्यादेशः भवति कम्बलार्णम् इति। एवं वसनार्णं, वसन इत्युक्ते वसनं नाम पटः इत्यर्थः। वसनार्णम्। एवं दशार्णम् इत्युक्ते काचन नदी भवति, अर्थात् दश ऋणानि, ऋणशब्दस्य अत्र जलानि इत्यर्थः। ऋणशब्दस्य दश ऋणानि यस्याम् एकस्यां नद्यां दश जलानि भवन्ति चेत् तस्य दशार्णम् इति, दशार्णा इति वदन्ति। एवमेव दश ऋणानि इत्युक्ते दुर्गभूमयः अपि भवन्ति। दुर्गभूमयः अर्थात् दुर्गभूमयः नाम दुःखेन गन्तुं शक्याः ये भूमयः भवन्ति ते भूमिः नाम भूः, जानन्ति खलु, पृथ्वी, तादृश भूमयः दुर्गभूमि। अर्थात् एवं कथयन्ति, पर्वतमध्ये भवन्ति खलु, पर्वतमध्ये गुहा इत्यादिकं भवन्ति खलु, तस्य दुर्गभूमयः कोटे इति कथयन्ति कन्नडभाषायां। तत्र दुर्गभूमयः दशार्ण इति कश्चन देशः इत्यभिप्रायः। दुर्गभूमयः, दुर्गभूमि विद्यमानदेशः दशार्णः। एवं ऋणशब्दस्य ऋणशब्दे परे अपि ऋणार्णम् इति भवति। अर्थात् एकस्य ऋणस्य परिहारार्थम् अन्यं प्रति धनं पृच्छामि चेत् ऋणस्य कृते ऋणं क्रियते, तदा ऋणार्णम् इति रूपं भवति इत्यभिप्रायः। एवं अनन्तरं सूत्रं विद्यते, तत्र अवगतमिति मन्ये। तत्र प्रवत्सतरकम्बलवसनार्णदशार्णानां ऋणे इति प्रार्णं वत्सतरार्णम् इत्यादि उदाहरणं। ऋणस्य अपनयनाय यद् अन्यदृणं क्रियते तद् ऋणार्णम्। एकस्य ऋणस्य अपनयनाय अन्यदृणं क्रियते चेत् तद् ऋणार्णम् इति कथ्यते। दशार्णः देशः,
नदी च दशार्णा इति ऋणशब्दः दुर्गभूमौ जले च विद्यते दुर्गभूमौ इति दुर्गभूमर्थे भूम्यर्थे एवं जले च जल इत्यर्थेऽपि ऋणशब्दः विद्यते इत्यभिप्रायः। एवं अनन्तरम् इदानीं किञ्चित् सूत्रं वक्ति उपसर्गात् ऋतिदातौ इति। उपसर्गात् ऋतिदातौ इति त्रिपदात्मकं सूत्रं वर्तते इदम्। उपसर्गात् ऋतिदातौ आद्गुणः इत्यनेन सूत्रेण आत् इत्यनुवर्तते पञ्चम्यन्तं तत् तथा च पञ्चम्यन्त अनुवर्तनात् आत् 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 उपसर्गात् इति। उपसर्गात् इत्यस्य आत् इति विशेषणं भवति तथा च विशेषणं भवति इत्युक्तत्वात् विशेषणं तदन्तस्य संज्ञा स्यात् इति विशेषणं तदन्तस्य संज्ञा भवति अर्थात् अकारान्तात् इति रूपम् अकारान्तात् इत्यर्थः लभ्यते। तथा च अकारान्तात् उपसर्गात् एवं ऋति इत्यस्ति धातौ इत्यस्ति तथा च धातौ इत्यस्य ऋति इति विशेषणं भवति। विशेषणं भवति इत्युक्तत्वात् किं भवति तत्र विशेषणम् अर्थात् यदि अल् ग्रहणं सप्तम्यन्ततया अल् ग्रहणं कृत्वा विशेषणं कुर्मः चेत् तदा किं भवति यस्मिन् विधिस्तदादा वल् ग्रहणे इति परिभाषया आदौ इति तत्र स्वीकरणीयं भवति। तथा च ऋकारादौ धातौ परे इति। एवं वृद्धिरेचि इति सूत्रेण वृद्धिः एचि इति च वृद्धिः इति अनुवर्तते एचि इति न एकपूर्वपरयोः इति अधिकारसूत्रं वर्तते। तथा च एवं सूत्रार्थः लभ्यते अवर्णान्तात् उपसर्गात् ऋकारादौ धातौ परे वृद्धिः एकादेशः स्यात् इति सूत्रार्थः सम्पद्यते। एवं सूत्रार्थे कृते तत्र किं वक्ति इदानीम् उदाहरणं पश्यतु। उपऋच्छति इत्यस्ति। उपऋच्छति इत्यवस्थायाम् उप इत्यत्र पकारोत्तर अकारः अवर्णः वर्तते अवर्णान्त उपसर्गः तस्मात् परे ऋच्छति इत्यत्र ऋकारादिः धातुः वर्तते अतः अनयोः पकारोत्तर अकारस्य एवं ऋकारस्य च अनयोः वर्णयोः एकः वृद्धिः आदेशः भवति। सः वृद्धिः कः भवति इत्युक्ते आर् इत्याकारः अर्थात् आकारः भवति। वृद्धिः नाम कण्ठ एवं मूर्धस्थान तथा च तत्र कण्ठमूर्धस्थानवर्णः वृद्धौ नाम यः कोऽपि नास्ति अतः तत्र उरण्रपरः इति सूत्रेण ऋकारस्थाने यः अण् सः रपरः भवति इत्युक्तत्वात् तत्र किं भवति आर् इत्यादेशः भवति तदा उपार्च्छति इति रूपम्। एवमेव प्राऋच्छति इत्यवस्थायामपि प्रार्च्छति इति रूपं सिद्ध्यति इत्यभिप्रायः। एवं अनन्तरम् अत्र आक्षेपः क्रियते भोः उपार्च्छति इत्यत्र प्रार्च्छति इत्यत्र प्राऋ इत्यस्ति उपाऋ इत्यस्ति ऋ इति यः रेपः श्रूयते तस्य रेफस्य विसर्गः स्यात् इति अत्र आशङ्कते। विसर्गः स्यादिति केन सूत्रेण इत्युक्ते करवसानयोः विसर्जनीयः इति सूत्रेण खरि अवसाने च पदान्ते खरि अवसाने च रेफस्य विसर्गः इत्याशङ्कते। तत्र भोः तत्र उपार् इत्यत्र यः रेपः विद्यते पदान्ते एव नास्ति। खर्वर्णस्य परे खर्वर्णः परे वर्तते परन्तु पदान्ते रेपः नास्ति। कुतः प्रा इति पदं प्रार् इति पदं न भवति अतः तस्य करवसानयोः विसर्जनीयः इति सूत्रे तावत् करि अवसाने च परे रेपस्य विसर्जनीयः स्यात् पदान्ते इत्युक्तवन्तः। पदान्ते भवति पदान्ते इत्युक्तत्वात् पदस्य अन्ते नास्ति इति कृत्वा तत्र कथं भवति विसर्गः इत्याक्षेपे तत्र पदान्तत्वं सम्पद्यते सम्पादनं कुर्मः इति वदन्ति। कथम् इत्युक्ते तत्र सूत्रं वक्ति अन्तादिवच्चा इति। अन्तादिवच्चा इति अत्र अन्तादिवत् च
अन्तादिवच्च इति अत्र एकपूर्वपरयोः इति सूत्रम् अनुवर्तते। तथा च यथासङ्ख्यमनुदेशसमानाम् इति परिभाषा अपि अत्र अन्तादिवत् इत्यस्य क्रमेण अन्वयः तथा च पूर्वपरयोः भवन् एकः आदेशः पूर्वस्य अन्तवत् स्यात् इति लभ्यते। एवं परस्य आदिवत् स्यात् इति एवं लभ्यते। अर्थात् अन्तादिवच्च इति सूत्रस्य अयम् अभिप्रायः योऽयम् एकादेशः सः पूर्वस्य अन्तवत् परस्य आदिवत् इति भवति। इदानीं पश्यतु, यत्र एकादेशः भवति यत्र तत्र अंशद्वयं भवति, पूर्वभागः उत्तरभागः इति परभागः इति। इदानीम् उदाहरणार्थम् अत्र उपऋच्छति इत्यस्ति। उपऋच्छति इत्यत्र आर् इत्यादेशः भवति। तत्र उप इति पूर्वभागः वर्तते, ऋच्छति इति परभागः वर्तते। एकादेशः नाम आर् इति एकादेशः। सः आर् एकादेशः पूर्वस्य अन्तवत् इत्युक्ते पूर्वस्य नाम पूर्वभागस्य पूर्वभागः यः वर्तते उप इति भागः वर्तते। उप इत्यवस्थायां तत्र किं भवति, उप इत्यस्य याः संज्ञाः भवन्ति। उदाहरणार्थम् उप इत्यस्य उपसर्गसंज्ञा वर्तते, तथा च उपार् इत्यस्यापि उपसर्गसंज्ञा भवति। एवमेव पदसंज्ञा वर्तते उप इत्यस्य, तदपि भवति, पदसंज्ञा अपि भवति। गतिसंज्ञा वर्तते उप इत्यस्य, सोऽपि उपार् इत्यस्य भवति। तथा च पूर्वभागस्य उप इत्यस्य याः संज्ञाः याः भवन्ति ताः सर्वाः अपि उपार् इत्यस्यापि आर् इत्यस्यापि भवति। एवम् आर्च्छति इत्यस्य पूर्वस्य अन्तवत् परस्य आदिवत् इत्युक्ते परभागः यः वर्तते ऋच्छति इति, तस्य धातुत्वं वर्तते, तिङन्तत्वं वर्तते, पदसंज्ञा वर्तते, इत्यादिकं किं किं वर्तते, ताः सर्वाः अपि संज्ञाः अस्यापि आर्च्छति इत्यस्यापि भवति इत्यभिप्रायः। तथा च इदानीं पूर्वस्य अन्तवत् इति यदि स्वीकुर्मः, पूर्वभागस्य, श्रूयते वा भोः? नैव श्रूयते। श्रूयते? कट्ट भवति इति मन्ये। इदानीं श्रूयते वा? जी सर। कट्ट अभवत् वा? जी सर। भवतु, किञ्चित् वर्तते। तथा च इदानीं पूर्वस्य अन्तवत् इति यदि स्वीकुर्मः, पूर्वभागः नाम उपार् इति। उपार् इत्यस्यापि उप इत्यस्य याः संज्ञाः वर्तन्ते, पदसंज्ञा वर्तते, एवं गतिसंज्ञा, एवं उपसर्गसंज्ञा, ताः सर्वाः अपि उपार् इत्यस्यापि वर्तते इति कृत्वा तत्र किं भवति, उपार् इत्यस्य पदसंज्ञा वर्तते। पदसंज्ञायां सत्यां तत्र आक्षेपः क्रियते, करवसानयोः विसर्जनीयः इति विसर्गः स्यात् इति। तत्र तदेव वक्ति, अन्तादिवच्च योऽयम् एकादेशः सः पूर्वस्य अन्तवत् परस्य आदिवत् स्यात् इति रेपस्य पदान्तत्वे तदा करवसानयोः विसर्जनीयः, करवसानयोः विसर्जनीयः द्विपदात्मकं सूत्रं वर्तते इदं सूत्रं। तथा च खर्च अवसानञ्च करवसाने तयोः करवसानयोः इति विग्रहवाक्यं भवति। तथा च खरी अवसाने च, अवसानं नाम विरामोवसानम्, उत्तरत्र वक्ति विरामोवसानम् इति। तथा च खरी अवसाने च परे रेपस्य विसर्जनीयः स्यात् पदान्ते इति, पदस्य इत्यधिकृतं वर्तते।
तथा च जी सर। पदस्य इत्यधिकृतत्वात् तथा च किं भवति विसर्जनीयः स्यात् इति पदस्य इति अधिकृतस्य विशेषणं वर्तते तथा च पदान्ते इति वदति तथा च विसर्गः स्यादित्याक्षेपे तत्र भोः अन्तवद्भावेन पदान्तरेपस्य न विसर्गः इति अन्तवद्भावम् आश्रित्य यत्र पदान्तरेपस्य विसर्गः क्रियते तत्र विसर्गः न भवति इति कथं ज्ञायते इति चेत् महर्षिः ज्ञापितवान् वर्तते अस्माकं कुत्र इत्युक्ते उभयतर्क्षु कर्तरि चर्षि देवतयोः इत्यादिषु तत्र पश्यतु उभयतर्क्षु उभयता ऋक्षु इत्यवस्थायां तत्र गुणः भवति उभयता इत्यत्र आकारस्य एवं ऋक्षु इत्यत्र विद्यमान ऋकारस्य च गुणः नाम अर्वर्णः भवति अर्वर्णे सति तत्र किं भवति उभयतर्क्षु इति भवति यद्यपि तत्रापि विसर्गस्य अवकाशः विद्यते अनेनैव भावे अनेनैव क्रमया अनेनैव क्रमेण तथा च अन्त परस्य आदिवत् पूर्वस्य अन्तवत् इति स्वीकृत्य पूर्वस्य अन्तवत् इत्युक्ते तत्र पूर्वभागस्य अन्तवत् पदत्वं वर्तते इति कृत्वा तत्रापि विसर्गः स्यात् परन्तु महर्षिः तत्र विसर्गं न निर्दिष्टवान् परन्तु तत्र रेपः एव वर्तते एवमेव कर्तरि चर्षि देवतयोः इत्यत्रापि च ऋषिदेवतयोः इत्यत्र चर्षि इति भवति गुणः भवति तत्रापि रेपः एव श्रूयते न तु विसर्गः यदि विसर्गः स्यात् इति तस्य मनसि स्यात् अर्थात् महर्षेः मनसि स्यात् तर्हि तत्र विसर्गनिर्देशः अपि स्यात् परन्तु तथा निर्देशं न कृतवान् अतः अन्तवद्भावेन विसर्गः न कर्तव्यः इति ज्ञायते अस्माभिः अतः तत्र विसर्गः न भवति अर्थात् करवसानयोः इति विसर्गः न भवति इत्यभिप्रायः तथा च उपार्च्छति प्रार्च्छति इत्येव भवति न अन्यद्रूपं भवति इत्यभिप्रायः एवम् इतोपि तत्र यद्यपि प्रक्रिया समाप्ता तस्य आक्षेपः विद्यते सूत्रस्य विषये सः आक्षेपः कः इति श्वः पश्यामः भवत् अद्यालं व्यासाय भवनाशाय श्रीशाय शुद्धविद्याय मध्वाय च नमो नमः विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिं हरये नमः।